नमस्सर्वेभ्यः। अद्य समासवर्गस्य 11 पाठः। अद्य वयं बहुव्रीहिसमासस्य विषये जानीमः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। समासानाम् अध्ययनं कुर्वन्तः स्मः। तत्र समासः प्राधान्येन चतुर्विधः भवति। अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इति। तत्र तत्पुरुषसमासः अस्माभिः दृष्टः। तत्र पुनः सामान्यतत्पुरुषः, कर्मधारयः, द्विगुः, नै प्रभृतयः इति चत्वारः भेदाः। तत्र अन्तर्भेदाः इति सर्वं ज्ञातवन्तः। द्वन्द्वसमासः अपि गतवर्गे दृष्टः। द्विविधः द्वन्द्वः, इतरेतरयोगः, समाहारः चेति। तत्र द्विगुसमासस्य द्वन्द्वसमासस्य च नियमान् एकवारं पुनरावृत्य अग्रे सरामः। द्विगुसमासस्य एकः प्रभेदः अस्माभिः अधीतः, समाहारद्विगुः इति। तत्र पूर्वपदं संख्यावाचकं भवति, उत्तरपदं सुबन्तं भवति। तत्र समाहारार्थः, समूहार्थः समस्तपदेन ज्ञायते। यथा त्रयाणां लोकानां समाहारः त्रिलोकी, त्रयाणां भुवनानां समाहारः त्रिभुवनम् इत्यादि उदाहरणानि दृष्टानि। द्वन्द्वसमासः द्विविधः भवति। इतरेतरद्वन्द्वः, समाहारद्वन्द्वः इति। वस्तुतः द्वन्द्वसमासे विशिष्टनियमः नास्ति। सुबन्तः सुबन्तः इत्येव पूर्वपदम् उत्तरपदं च, तयोः समुच्चयः चकारः, चार्थे द्वन्द्वः इति नियमः। च इत्यस्मिन् अर्थे उभयोः सुबन्तयोः एकत्र अन्वयः, मिलित्वा अन्वयः क्रियते द्वन्द्वसमासे। यत्र उभयोः अवयवयोः पृथक् पृथक् प्रतीतिः भवति तत्र इतरेतरद्वन्द्वः इति कथयामः। यथा रामः च कृष्णः च रामकृष्णौ इति। यत्र तु अवयवानां पृथक् पृथक् प्रतीतिः नास्ति, समूहत्वेन समुदायत्वेन एव प्रतीतिः भवति, तत्र समाहारद्वन्द्वः। पाणी च पादौ च एतेषां समाहारः पाणिपादम् इति। यत्र समाहारः भवति, समाहारद्विगुः वा समाहारद्वन्द्वः वा, तत्र एकवचनान्तम् एव भवति इति नियमः। समाहारद्वन्द्वः सर्वदा नपुंसकलिङ्गे भवति। समाहारद्विगुः स्त्रीलिङ्गे अथवा नपुंसकलिङ्गे भवति। समाहारद्विगौ पूर्वपदं संख्यावाचकं भवति। तेन द्विगु द्वन्द्वयोः भेदः ज्ञातुं शक्यः। सो इदानीम् अस्माभिः तत्पुरुषसमासस्य भिन्नप्रभेदाः तथा द्वन्द्वसमासश्च दृष्टः। अग्रिमः समासः अस्ति बहुव्रीहिसमासः। सो बहुव्रीहिसमासः अत्यन्तं प्रसिद्धः, काव्येषु सर्वत्र अत्यन्तम् उपयुक्तः समासः। Okay, it's a very frequent kind of समासस्। कानिचन प्रसिद्धानि उदाहरणानि आदौ पश्यामः। पीतम् अम्बरं यस्य सः पीताम्बरः। पीतं नाम पीतवर्णम् इत्यर्थः, येल्लो garment, a golden colored garment. पीताम्बरः, he who wears a golden colored garment. अम्बरं वस्त्रम् इति। अतः पीताम्बरः। सामान्यतः विष्णुः पीताम्बरः इति कथ्यते। तस्य वस्त्रं वेष्टि इति यत् कथ्यते, तस्य वर्णः पीतवर्णः इति। हतः
रावणः येन सह, by whom Ravana was killed. हत रावणः श्रीरामः. चन्द्रः मौलौ यस्य सः चन्द्रमौलिः. He in whose head there is Chandra, moon. चन्द्रमौलिः शिवः. अविद्यमानः पुत्रः यस्य सः. He who does not have a son is aputrah. गजाननम् इव आननं यस्य सः गजाननः. So he whose face or head resembles the head of an elephant. गजाननः. एते सर्वेपि बहुव्रीहि समासस्य उदाहरणानि. Okay. अत्र सर्वत्र the common feature identifying बहुव्रीहि samasa, especially when you know the vigraha, is तत्र यत् शब्दस्य प्रयोगः. यस्य सः, येन सः इत्यादि प्रयोगाः क्रियन्ते. So that is one identifying feature of बहुव्रीहि samasa. And even more, the exact way of determining what is बहुव्रीहि is बहुव्रीहि समासः अन्य पदार्थ प्रधानः इत्युच्यते. So this यस्य सः येन सः, everything denotes that अन्य पदार्थ. तर्हि अन्य पदार्थ प्रधानः इत्युक्ते किम् इति किञ्चित् अवगन्तव्यम्. समासस्य अध्ययनं वयं यदा कुर्मः तदा एतानि वाक्यानि प्रायेण श्रूयन्ते. प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः, प्रायेण उभयपदार्थप्रधानः द्वन्द्वः, अन्यपदार्थप्रधानः बहुव्रीहिः, पूर्वपदार्थप्रधानः अव्ययीभावः इति चत्वारि वाक्यानि श्रूयन्ते. So we identify or classify the compounds, the four kinds, Tatpurusha, Dvandva, Bahuvrihi, Avyayibhava, using this attribute called Pradhanya. Kimuchyate Tatpurushe Uttara Padarthaha Pradhanam. Dvandve Ubhaya Padarthasya Pradhanyam. Bahuvrihau Anya Padarthasya Pradhanyam. Avyayibhave tu पूर्व पदार्थस्य प्राधान्यम् इति नियमः अस्ति. किन्तु प्राधान्यं नाम किम् इति तत्र पुनः प्रश्नः. यथा इदानीं राजदूतः इति पदमस्ति. राज्ञः दूतः, the messenger of a king. तत्र कः प्रधानः? Who is important? यदि अर्थदृष्ट्या पश्यामः, if we look at the meaning, then we would say a king is more important or takes precedence over the duta. But that is not what we mean by pradhanya or importance in samasa. So the importance is not for the artha of it, rather as in not for who is important, more important among them. Pradhanyam ityukte kriyaya gunena va anvayaha. So relating to a kriya or to a guna is what we call as pradhanya in this context, in the context of samasas. उदाहरणम् इदानीं राजदूतः इत्यस्ति. अत्र वयम् एकां क्रियां योजयामः. यथा राजदूतः गच्छति इति वाक्यं, क्रिया, गमनक्रियां योजयामः. इदानीं राजदूतः गच्छति इति वाक्ये गच्छति इति क्रिया अस्ति. कः गच्छति? राजा गच्छति वा दूतः गच्छति वा इति प्रश्नः. क्रियया सह साक्षात् अन्वयः कस्य पदार्थस्य भवति? अत्र द्वौ पदार्थौ स्तः. राजा इति एकः, दूतः इति अपरः. तयोर्मध्ये कस्य क्रियया सह अन्वयः भवति? अत्र राजा गच्छति वा दूतः गच्छति वा?
इति चेत् दूतः एव गच्छति, राजा न गच्छति। राजदूतः गच्छति इत्युक्ते दूतः एव गच्छति, न तु राजा। अतः राजदूतः इति समासे दूतस्य एव प्राधान्यं, न तु राज्ञः। एतदेव प्राधान्यम्. So I'll explain again. It's a very important concept in samasa. So what is pradhana? That which directly relates to a kriya or to a guna, to either an action or to an attribute is pradhana. So when you add a kriya to a samasta pada, so what is directly associated? So when we say the Rajaduta goes, who goes? Is it the messenger who goes or the king? So it is the messenger. Therefore, in Rajaduta, Duta ityasya pradhanyam. Uttara padartha pradhanah. So this samasa is called Uttara padartha pradhana. Okay. Next, so we'll see a few other similar examples. What you will find is in Tatpurusha Samasa. Tatpurusha Samasa is mostly Uttara Padartha Pradhana. Koopa Patitaha ityasti. Koopam Patitaha, Koopa Patitaha. Tatra Koopa Patitam Uddharati. So lifts Koopa Patita. So who is lifted? Kam Uddharati. Koopam uddharati va, patitam uddharati va. Yaha patitaha tameva uddharati, natu koopam. So one does not lift up the well. So who is lifted up? He lifts the one who has fallen. Ataha patita ityasya pradhanyam. Uttara padartha pradhanah. Shastra praveenah. Shastra praveenah vadati इति वदामः. तत्र शास्त्रं वदति वा प्रवीणः वदति वा इति चेत् प्रवीणः एव वदति. अतः उत्तरपदार्थप्रधानः तत्पुरुषसमासः. अत्र क्रिया अस्ति. You can also add a guna as a visheshana, as in चतुरः. शास्त्रप्रवीणः चतुरः इत्युक्ते चातुर्यं कुत्र अस्ति? शास्त्रे अस्ति वा प्रवीणे अस्ति वा इति चेत् प्रवीणे एव अस्ति. अतः शास्त्रप्रवीणः इति उत्तरपदार्थप्रधानः. यत्र तु अन्यः समासः, यथा रामलक्ष्मणौ गच्छतः इति वदामः, तत्र गमनक्रियायां रामः गच्छति वा लक्ष्मणः गच्छति वा इति प्रश्नं पृच्छामः चेत् किम् उत्तरम्? उभौ अपि गच्छतः. रामः अपि गच्छति, लक्ष्मणः अपि गच्छति. तदा एव रामलक्ष्मणौ इति समासः भवति, द्वन्द्वसमासः. अतः उभयपदार्थप्रधानः द्वन्द्वः. द्वन्द्वसमासे सर्वदा यावन्तः पदार्थाः, if there are two, both are pradhana. If there are many, all of them are pradhana. युधिष्ठिर भीमार्जुन नकुल सहदेवाः युद्धं कुर्वन्ति इत्युक्ते एकः न युध्यते, सर्वे अपि युद्धं कुर्वन्ति इत्येव अर्थः. अतः द्वन्द्वसमासः उभयपदार्थप्रधानः इत्युच्यते. एवमेव पाणिपादं क्षालय. पाणी च पादौ च तयोः समाहारः. तत्र केवलं पाण्योः क्षालनं वा केवलं पादयोः क्षालनं वा न, उभयोः क्षालनम् एव अभिप्रेतम्. अतः द्वन्द्वसमासः उभयपदार्थप्रधानः. तत्पुरुषसमासः उत्तरपदार्थप्रधानः. द्वन्द्वसमासः उभयपदार्थप्रधानः. यदा तु बहुव्रीहिसमासं पश्यामः, चन्द्रमौलिं नमामि. चन्द्रः मौलौ यस्य सः, he who has a chandra in his मौली. मौली is head इत्यर्थः. अत्र कस्य नमस्कारः क्रियते?
चन्द्रस्य नमस्कारः वा शिरसः नमस्कारः वा? Whom are we bowing down to? Is it Chandra or is it the head? Kasya pradhanyam atra? Both together. Are we doing namaskara to the Chandra and the head? Say if I say Rama Lakshmanau namami, I bow down to Rama and to Lakshmana, right? Both of them. Or Sita Ramau namami, it is both to Rama and to Lakshmana. Here, are we doing to Chandra and to the head? No, it is neither Chandra nor the head. It is somebody who has the Chandra in his head. That is why we say Anya Padartha Pradhana. Ubhayam na. We are not referring either to Chandra or to Mauli. We are referring to somebody else who has Chandra in his Mauli. Yasya Maulau Chandraha Asti tam namami. That is why the yat shabda comes always in Bahuvrihi, because it is referring to somebody else who has some kind of relation with these two words. Okay, so yasya maulau chandraha asti tam shivam namami ityarthaha. Atra shivaha iti samase nasti. The two words of the samasa do not indicate Shiva independently, right? Ataha bahuvrihi samasaha anya padartha pradhanaha ityuchyate. Sarvatrapi पीताम्बरः गच्छति इति वदामः. तत्र पीतम् इत्युक्ते पीतवर्णः गच्छति वा? अम्बरं वस्त्रं गच्छति वा? न गच्छति. यः पीतवर्णम् अम्बरं धरति सः गच्छति इत्यर्थः. एवं बहुव्रीहि समासः अन्य पदार्थ प्रधानः इत्युच्यते. बहुव्रीहिः इति पदम् अपि बहुव्रीहि समासः एव. बहवः व्रीहयः यस्मिन्. It doesn't have a anvartha nama, that is that which has many wheat. Vrihi is paddy actually. So the word bahuvrihi is a bahuvrihi samasa, kintu tasya padasya arthaha kopi nasti. I mean, there is nothing about paddy or multiple paddies in the samasa itself, but that name is an example of bahuvrihi samasa. Okay. So evam bahuvrihi samasa, the identifying feature of bahuvrihi samasa is anya padartha pradhanya. So you have to bring in that yasya saha, yena saha, etc. So the two words existing in the samasa have to be related to an external padartha, which you should know what is the external padartha. Arthavaгаmanam vina asya vigraha kathanam kleshaya. Unless you know what is the intended meaning. It is true in all samasas. Atrapi tathaiva. Artham ashritya eva vigraha bhavati. Bahuvrihi samase bahavaha prabhedaha santi. Tatra sarve prabhedaha Kovida vargasya pathyakrame na santi. All of them are not prescribed. Vastutaha chatvaraha prabhedaha eva pathyapustake santi. Samanadhikarana bahuvrihihi, vyadhikarana bahuvrihihi, nai bahuvrihihi, saha purvapada bahuvrihihi iti chaturnam samasanam adhyayanam karaniyam asti parikshartham. Tatra panchamaha prabhedaha kaschid maya kinchid uchyate, because it's a very common type. Samanyataha kavyeshu vayam pashyamaha tena karanena panchamam prabhedam api kinchit pathamaha. Atra samanya udaharanani vigraham cha diyate, vigrahavakyam cha diyate. Pitambaraha,
पीतम् अम्बरं यस्य सः समानाधिकरण्यं नाम किम् कर्मधारय समासे अस्माभिः दृष्टम् उभयं पदम् एकमेव पदार्थं बोधयति विशेषण विशेष्य भावः इति यत् कथ्यते तदेव समानाधिकरण्यम् इति तत्र पूर्व उत्तरपदयोः समानाधिकरण्यं भवति चेत् समानाधिकरण बहुव्रीहिः अर्थात् समान विभक्तौ प्रथमा विभक्तौ भवति व्यधिकरण बहुव्रीहौ तु विभक्तिः भिद्यते चक्रं पाणौ इति सप्तमी विभक्तिः चक्रम् इति प्रथमा पाणौ इति सप्तमी विभक्ति भेदः अस्ति अतः व्यधिकरण बहुव्रीहिः इति उच्यते नै बहुव्रीहिः सरलं न इति आदौ भवति यथा नै तत्पुरुषे एवम् अत्रापि नै बहुव्रीहिः अस्ति सः पूर्वपद बहुव्रीहौ सः इति पदं भवति समस्तपदे स इति अपि भवति सः इत्यपि भवति विग्रहवाक्ये सः इति अव्ययं भवति तादृशः बहुव्रीहिः उपमान पूर्वपद बहुव्रीहिः पूर्वपदम् उपमानं भवति तत्तु उपमान पूर्वपद बहुव्रीहिः इति सामान्यं प्रत्येकमपि पठामः तस्य कः नियमः कीदृशानि उदाहरणानि भवन्ति इति आदौ समानाधिकरण बहुव्रीहिः अत्र केचित् प्रश्नाः सन्ति मौलि अर्थात् क्रेसेंट इत्यपि वा इति नास्ति मौलिः इत्युक्ते शिरः मस्तकम् इत्येव अर्थः व्यधिकरणम् इत्यस्य कः अर्थः इति इट इज द ऑपोजिट ऑफ समानाधिकरण that is two words referring to different objects is called व्यधिकरण इदानीं समानाधिकरण बहुव्रीहिं पश्यामः अत्र नियमः प्रथमान्तं विशेषणं पूर्वपदं भवति प्रथमान्तं विशेष्यम् उत्तरपदं भवति just like कर्मधारय you have विशेषण and विशेष्य उभयमपि प्रथमा विभक्तौ भवति so पीतम् अम्बरं यस्य सः पीताम्बरः अत्र केवलं पीतम् अम्बरं विशेषणं विशेष्यम् अस्ति चेत् पीताम्बरम् इति भवति कः अर्थः तदा पीतवर्णं वस्त्रम् इत्यर्थः तदा तु कर्मधारय समासः यत्र उत्तरपदस्य प्राधान्यम् अहं पीताम्बरं धरामि इत्युक्ते पीतवर्णयुक्तं वस्त्रं धरामि इत्यत्र वस्त्रस्य प्राधान्यं तदा तु कर्मधारय समासः भवति यदा तु अहं पीताम्बरं नमामि पीताम्बरं विष्णुं नमामि इति प्रयोगः तत्र पीताम्बरम् इत्युक्ते पीतवर्णं वस्त्रम् इत्यर्थः न यः पीतवर्णं वस्त्रं धरति तम् इत्यर्थः अतः बहुव्रीहि समासः so by looking at a samastapada you cannot decide which is the samasa artham ashritya eva samasah bhavati अत्र सर्वत्रापि तथैव in all these cases विशेषणं विशेष्यं सामान्यतः कर्मधारय समासः कर्तुं शक्यते किन्तु कः अर्थः विवक्षितः what is being conveyed by the samasa इति चिन्तनीयम् कृतं भोजनं येन सह कृतभोजनः he who has finished his meal केवलं भोजनं यदि विवक्ष्यते कृतं भोजनं कृतभोजनम् इति भवति कर्मधारय समासः कृतं भोजनं येन सह कृतभोजनः वीराः पुरुषाः यस्मिन् सह वीरपुरुषः ग्रामः कश्चित् ग्रामः यत्र वीराः पुरुषाः सन्ति वीरः पुरुषः वीरपुरुषः वीराः पुरुषाः यस्मिन् सः अपि वीरपुरुषः बहु धनं
यस्य सः बहुधनः क्षम्यताम्, there is a typo, so this is not बहुपुत्रः, बहुधनं यस्य सः बहुधनः, यस्य समीपे बहुधनम् अस्ति सः बहुधनः इत्यर्थः। एतानि उदाहरणानि अत्र यस्य येन यस्मिन् इति भवति किल, तत्तु सर्वासु विभक्तिषु भवति। द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी। प्रथमा विभक्तौ तु न भवति, यतोहि पदमेव प्रथमा विभक्तौ अस्ति। तत्र अन्यपदस्य सम्बन्धं बोधयितुं you can use all vibhaktis depending on the meaning. Praptodakah, praptam udakam yam saha, so that to which water has reached. Kashchid gramah नूतनतया किञ्चित् pipeline निर्मितं चेत् उदकं ग्रामं प्राप्तम्, अतः सः ग्रामः प्राप्तोदकः। सो प्राप्तोदकः इत्यस्य अर्थः कश्चित् ग्रामः, किञ्चित् नगरम्, it can be anything. Okay, we generally say प्राप्तोदकः ग्रामः to give an example of what is the अन्यपदार्थ. ग्रामः एव भवेत् इति नास्ति. It could be प्राप्तोदकं गृहं, यत्र गृहे there was no connection, you have newly got acquired a connection, so water comes, so that to which water has reached is praptodaka. Hataha danavaha yena saha, by whom the danavas were killed. Hataha danavaha yena saha hata danavaha. Samasa karane प्रक्रिया समानरीत्या भवति। पूर्वोत्तरपदयोः प्रातिपदिकं सन्धिः, प्राप्त उदक प्राप्तोदक, हत दानव हतदानव, दत्तं धनं यस्मै सः, he to whom money has been given, दत्तधनः। कश्चित् भिक्षुकः यः याचते तस्मै धनं दत्तं सः दत्तधनः। पतितानि पर्णानि यस्मात् सः, that from which leaves have fallen, some tree which has lost all its leaves. So patitani parnani yasmat saha patita parnah. Pitam ambaram yasya saha pitambarah. वीराः पुरुषाः यस्मिन् सः वीरपुरुषः। अर्थम् आश्रित्य द्वितीयातः आरभ्य सप्तमी पर्यन्तं विभक्तयः उपयोक्तुं शक्याः। ओके, अर्थम् आश्रित्य विभक्तिः प्रयोक्तव्या। यू कैन से दत्तं धनं येन सह, सः अपि दत्तधनः, दत्तधनः राजा, he who has given money, he by whom money was given, that can also be dattadhanah. Dattam dhanam yasmai saha, sopi dattadhanah. So without knowing the context you cannot split it correctly. Okay, you can take a guess, you cannot exactly say that it is this or that. Okay, इदानीं समस्तपदस्य किं लिङ्गं भवति, किं वचनं भवति इति पश्यामः चेत् बहुव्रीहिसमासः सर्वदा अपि विशेषणम्, अर्थात् त्रिषु लिङ्गेषु अपि भवति समस्तपदं। समस्तपदस्य लिङ्गं प्रसङ्गम् आश्रित्य, so a बहुव्रीहिसमास can exist in all lingas depending on what is your anya padartha. Yatha hataha danavaha yena saha hatadanavaha. Krishnaha, यदि कृष्णस्य विषये उच्यते तदा हतदानवः। हतः दानवः यया सा हतदानवा
दुर्गा। हतः दानवः यैः ते हतदानवाः देवाः. So lingam, vachanam, both of them depend on what is your anyapadartha. So hataha danavaha, the demon has been killed. By whom? Are you talking of a man or a woman or a group of men or a kulam? So hataha danavaha yena tat hatadanavam kulam, a family which has killed a demon. So the linga, it is a visheshana. Unless you know the visheshya, you cannot decide what is the linga, what is the vachana. So visheshyam ashritya lingam vachanam cha bhavati. Kasya samastapadasya lingam samastapadasya vachanam visheshyam ashritya bhavati. Trishu lingeshu api samastapadam bhavati. तत्पुरुष समासे उत्तरपदस्य लिंगं भवति सामान्यतः. द्वन्द्व समासे अपि उत्तरपदस्य लिंगं भवति. बहुव्रीहि समासे तु अन्यपदार्थः तस्य लिंगं तस्य वचनम् आश्रित्य समस्तपदस्य लिंगं वचनं च वक्तव्यम् इति एकः नियमः. इदानीं विग्रहवाक्ये किं वचनं भवति इति कश्चित् प्रश्नः. हतः दानवः वा हताः दानवाः वा इत्यादि. तत्र विग्रहवाक्यस्य वचनम् अर्थम् आश्रित्य भवति. यथा प्रसन्नवदनः इत्यस्ति. प्रसन्नवदनं ध्यायेत्. तत्र कति मुखानि भवन्ति? एकं मुखं सामान्यतः, unless you are talking about Ravana. So सामान्यतः एकं मुखम् इत्यतः प्रसन्नं वदनं यस्य सः. यदि रावणः प्रसन्नवदनः इत्युच्यते तदा तु प्रसन्नानि वदनानि इत्यपि वक्तुं शक्यते. सामान्यतः मुखम् एकम् इत्यतः प्रसन्नं वदनं यस्य सः. यदा तु विशालनेत्रः इत्यस्ति, नेत्रं नेत्रे द्वे भवतः, अतः विशाले नेत्रे यस्य सः. He whose eyes are both vishala. If there is a mismatch, then it won't be a visheshana. You would not call vishala netra. So vishala netraha ityukte netradvayamapi vishalam ityeva arthah vivakshitah. Atah vishale netre yasya saha. दीर्घकेशः. केशाः कति भवन्ति? एकमपि न, द्वे अपि न, बहवः केशाः. अतः दीर्घाः केशाः यस्य सः. दीर्घकेशः. सर्वत्रापि समस्तपदस्य एकवचनान्तत्वमेव, किन्तु विग्रहवाक्ये यदा वचनम् उच्यते अर्थम् आश्रित्य वक्तव्यम्. एतत्तु सामान्यतः ज्ञायते. यत्र तु न ज्ञायते तत्र सर्वं समानम्. एकः दानवः हतः चेदपि, द्वौ दानवौ हतौ चेदपि, बहवः हताः चेदपि हतदानवः इत्येव समासः. समासे वचनभेदः न ज्ञायते. You can either split it in ekavachana or dvivachana or bahuvachana. In such cases where there is no asin, you cannot take a call. In cases where based on the meaning you can take a call, like a face is one or eyes are two or hair is many. So where depending on the meaning, if you can decide, you can decide. Otherwise it doesn't make a difference to the samasta pada. समस्तपदे तु प्रातिपदिकं भवति इत्यतः समानमेव. स्पष्टं? केऽपि प्रश्नाः सन्ति वा? अस्तु, शीघ्रम् अभ्यासद्वयं कृत्वा समापयामः. गृहं गत्वा पुनः पठन्तु. बहुव्रीहिसमासः बहु मुख्यः. It's a very important samasa and one which you will
see commonly, okay, very commonly use it. Atah अभ्यासं कुर्वन्तु. अत्र इदानीम् अभ्यासद्वयं कुर्मः. प्रश्नाः सन्ति चेत् अनन्तरं वक्ष्यामि. शीघ्रम्. Anybody wants to volunteer, please raise your hands. उषा भगिनी. पीतं क्षीरं येन सह. पीतक्षीरः. कश्चित् बालः यः क्षीरं पीतवान् सः पीतक्षीरः. by whom milk has been taken. He has already finished drinking milk ityarthah. Agrimam. Umadevi Bhagini, you have to unmute yourself. Udhritam jalam yasyaha sa. Udhrita jalam sa. Udhrita jala. Samyak. Udhrita jala nadi. So she, from whom, yasyaha is panchami. So water has been taken, udhritam, lifted up ityarthah. So udhrita jala nadi. So this is just a sample. It need not be nadi. It can be anything else which fits the meaning. Bahavaha janaha yasmin tat. Uma Bhagini. Swati Bhagini. Bahujanaha. Bahujana. Napumsakalinga. Bahujanam. Bahujanam griham. Yasmin grihe bahavaha janaha santi. Bahujanam griham. Sujata Bhagini. Likhitam chitram yaihi te. Likita chitrani te. Oh, likita chitraha. Likhita chitraha. Samyak. Likhita chitraha balaha. Srimati Bhagini. Ashta bhujaha yasyaha sa. अष्टभुजा. Ashtabhuja. श्रूयते वा? श्रूयते. अष्टभुजा देवी. अष्टभुजाः यस्याः सा अष्टभुजा. बहु प्रसिद्धं. दश आननानि यस्य सः. रामकृष्णराव महोदय. दशानन. दशानन पूर्णं सः. न दश आननानि यस्य सः दशाननानि. दशानन विभक्तिः. दशाननः पुल्लिङ्गं. यस्य सः इत्यर्थी. अतः पुल्लिङ्गं. न दशाननः रावणः. यस्य सः इत्यस्ति. अतः पुल्लिङ्गे दशाननः रावणः. विग्रहवाक्यं वक्तव्यं. वक्रतुण्डः. महादेवन महोदय. वक्रं तुण्डं यस्य सः वक्रतुण्डः. सम्यक्. वक्रं तुण्डं यस्य सः वक्रतुण्डः. He whose face or trunk is curved. अतः वक्रतुण्डः. धृतपुष्पा नारी. रघुपति महोदय. धृतपुष्पा किं लिङ्गं पुष्पशब्दः? धृतं पुष्पं सा स्त्रीलिङ्गे नारी. या. यया. धृतं पुष्पं
यया सा अथवा धृतानि पुष्पाणि. If it's a rose, it could be धृतं पुष्पम् अथवा अन्यानि पुष्पाणि चेत् धृतानि पुष्पाणि. उभयथापि समस्तपदं तु धृतपुष्पा इत्येव. पतितपुष्पा लता. महालक्ष्मी. पतितानि पुष्पाणि यस्मात् स्त्रीलिङ्गे यस्मात् यस्याः सा. सम्यक्. पतितानि पुष्पाणि यस्याः सा लता पतितपुष्पा. So a creeper from which all the flowers have fallen. Datta dakshinaha vipraha. Mahadevan Mahodaya. दत्ताः दक्षिणाः यस्याः यस्य येषां. Which vibhakti do we use to say given to somebody? दत्ताः दक्षिणाः विप्राः दत्ताः दक्षिणाः द्वितीया विभक्ति अस्ति किल? कथं वदति? How would you say dakshina? We give dakshina to vipras. Sorry. दत्ताः दक्षिणाः स्तात् चतुर्थी विभक्ति भवति अस्ति किल? चतुर्थी. दत्ताः दक्षिणाः यस्मै याभ्यां यस्मै ताभ्यां बहुवचनं ताभ्यां. No, याभ्याम is vivachanam. What is bahuvachanam? तैः. Sorry. ताभ्यः तेभ्यः. तेभ्यः. So datta dakshina अथवा दत्ताः दक्षिणाः उभयथापि. येभ्यः ते. So to whom the dakshina was given. Datta dakshina yebhyah te datta dakshinaah. Vishala marga nagari. Jayashri Bhagini. Vishala margaah yasyaah sa. Punaha. Vishalaah margaah yasya sa. Vishala marga. So अत्र उभयथापि वक्तुं शक्यते. विशालाः मार्गाः यस्याः सा अथवा यस्यां सा. So in which city there are wide roads or that city which has wide roads. षष्ठी सप्तमी उभयं वक्तुं शक्यते. सम्यक्. अन्तिमं प्राप्तोदकं गृहं. चन्द्रशेखरन् महोदय. प्राप्तमुदकं यं तं. प्राप्तमुदकं यत् तत्. गृहं नपुंसकलिङ्गे अस्ति इत्यतः यत् तत् प्राप्तोदकं गृहं. सम्यक्. अद्यतन अभ्यासे बहुव्रीहिसमासस्य उदाहरणानि दीयन्ते. कृपया सम्यक् अभ्यासं कुर्वन्तु. अग्रिमसप्ताहे पुनः अन्यप्रभेदान् पश्यामः. अस्य विषये इतोपि किञ्चित् ज्ञातव्यमस्ति. तद्दृष्ट्वा अग्रे पठामः. अद्य ज्ञातं बहुव्रीहिसमासः अन्यपदार्थप्रधानः भवति. तत्र समासे प्राधान्यस्य निर्णयः कथं भवति, क्रियायाः अथवा गुणस्य योजनेन कर्तुं शक्यते इति ज्ञातवन्तः. समानाधिकरणबहुव्रीहेः उदाहरणानि दृष्टानि. तत्र पूर्वपदं विशेषणम् उत्तरपदं विशेष्यं भवति. यत् शब्दः विग्रहे भिन्नासु विभक्तिषु भवति. येन सह, यस्मै सह, यस्य सह इत्यादि.
समस्तपदस्य लिङ्गं वचनं च विशेष्यम् आश्रित्य भवति। विशेष्यस्य यथा लिङ्गं वचनं तथा समस्तपदस्यापि भवति। विग्रहे तु अर्थम् अनुसृत्य लिङ्गं निर्धारितं भवति, which ever is the linga of that word. वचनं तु अर्थम् आश्रित्य भवति इति अद्यतनपाठस्य संक्षेपः। हस्तमुन्नयन्तु अथवा लिखित्वा प्रेषयन्तु। ये प्रश्नाः सन्ति तत्र उच्यते। जयश्री भगिनी, कः सन्देहः वीरपुरुषः विषये? भगिनी, यस्मिन् वीरता यस्मिन् इति I mean, what is conveyed there? It is वीरता अस्मिन् वीरः पुरुषः विशेषणपूर्वपदम् इति भाति। Village, no, that village which has brave men. Oh, okay. If it is a brave man himself, it would be Veeraha Purushaha, Veera Purushaha. So a place, so there are many villages where they habitually go to the army. So Veera Purushaha Sahagrama. धन्यवादः। समासलक्षणे प्रायः इति किम् इति पृष्टं। प्रायः उत्तरपदार्थप्रधानः तत्पुरुषः इति अपवादाः सन्ति। It is not that 100% of Tatpurusha is Uttara Padartha Pradhana, or that 100% of Avyayi Bhava is Purva Padartha Pradhana. Apavadaha santi, ataha mostly ityuchyate. So if Hataha Danavaha, it is one Danava is killed, will the word change? I think I've already answered it. It will not change. Okay. Why do Hatadanavaha Patitaparanaha Veerapurushaha become Bahuvachanam? As in the Vigraha, I think it was intended. Because generally it is not like one leaf falls from a tree, or if there is just one brave man, you don't call a village as Veerapurusha. So it is generally there are so many valorous men, then that is why we do it in Bahuvachana. Technically, whether we split it in Ekavachana or Bahuvachana will not change the Samasta Pada. So what is the difference between Nai Bahuvrihi and Nai Tatpurusha? We will understand in the next class. Right? In Dashananaha, even though there is a number, there is not Dvigu option in Bahuvrihi. Dvigu is a different Samasa, Bahuvrihi is a different Samasa. Dvigu comes under Tatpurusha. So I think we saw at the end of last class, for a Sankhya, it is not only Dvigu. So a number as Purvapada can be Karmadharaya, can be Dvigu, can be Bahuvrihi. So purely depending on the meaning. Okay. Mohan Mahodaya. Namaste. Is it is called Nai Bahuvrihi, but I heard it as Nany Bahuvrihi. Nany, Nyakara, Jaja, Jajanya. Yeah, correct. So is it called Nany also? Nany Bahuvrihi? Sorry, Nanja. No, the Jakara sound is not there. No, not Ja. Nany Bahuvrihi. No, the Nanya is as in how you pronounce it, cha cha ja ja nya. That nya is there. Correct. So Nanya or Nyai, how is this Nyai is coming? I didn't understand. That is that Avyaya is technically there is the na in the back end there is one extra nyakara there which we call an anubandha or a marker letter. So I think you will know more when you study technical Vyakarana. Basically there is no difference. The na itself is called as Nanya. Okay. Okay. So we'll stop here. We'll continue tomorrow. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishirasmi guror matirasmi gurau mama pahi guru.